नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। पञ्चविंशत्युत्तर द्विसहस्रतमवर्षस्य आद्यपादे भारतराष्ट्रे कार्यानविपण्यां वर्धिता प्रतिसन्धिः आसीत्। निर्मितानां वाहनानां क्रये जनाः विमुखाः आसन्। मारुतिप्रभृतयः कार्यानसङ्घाः विक्रयस्य मान्द्यपश्चात्तरे सञ्जाते सति निर्माण उत्पादनं न्यूनीकुर्वन्ति स्म। अस्य पश्चात्तरे कर्मकराणां कर्मविषये प्रतिसन्धिश्च अजायत। भाग्यवशात् केन्द्रसर्वकारः वस्तुसेवाकरनियमे औदार्यसमीपने कृते सति कार्यानानां मूल्ये न्यूनत्वम् अजायत। तथा अक्टोबर्-नवम्बर् मासयोः विक्रयसङ्ख्याः उन्नतिं प्रापिताः च। डिसेम्बर् मासे अपि ईदृशी अवस्था सञ्जाता भविष्यन्ति इति मन्यन्ते। अप्रतीक्षितरीत्या वर्धित आवश्यकता सञ्जाते सति बहुषु कार्याननिर्माणप्रदर्शनशालासु वाहनानाम् ऊनत्वं समभवत्। अतः एव वाहनानां प्रतीक्षाकालः 45 दिनानि यावत् विस्तारं गतः च। दशोत्तर-द्विसहस्रतमवर्षस्य डिसेम्बर् मासस्य 18 दिनम् अरबीभाषा दिनमिति नाम्ना ऐक्यराष्ट्रसभा अन्वाचरत्। 25 राष्ट्रेषु औद्योगिकभाषा इयं। लोकेषु 50 कोटि उपरि जनाः भाषन्ते च। अधुनातनकाले शिक्षा, संस्कृति, वाणिज्य, पर्यटनमेखलासु च अरबीभाषापरिज्ञानम् अनन्तसाध्यताः एव उद्योगार्थिनां पुरतः सन्ति। केरळराज्ये च 50 लक्षं जनाः अरबीभाषायां साक्षराः सन्ति। विज्ञानसाङ्केतिकमेखलासु समस्त आविष्कार परिवर्तनविषयेषु च नूतनपदप्रयोगेषु योगदानं कर्तुं च अनया भाषया शक्यते। निर्मितबुद्धिविषये इतरभाषाः अपेक्षया अग्रिमा भाषा भवतीति तज्ञानां मतं। धन्यवादः।